राम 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 सर्वेशम हार्दं स्वागतम। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा। कुर्वे सेवां च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतौ व्योम्नि, ह्यालयं रमते मुदा। संस्कृतिं चैव संस्कारम्, विन्दते नात्र संशयः। सर्वेषां हार्दं स्वागतम्। अद्य वयं दाधातोः पुनः सहधातोः कर्मणि रूपाणि कथं भवन्ति इति पठामः। हस्तम् उत्तोलयन्ति चेतेव भवन्तः सन्ति इति अहं ज्ञातुं शक्नोमि। सो प्लीज रेज योर हैंड। अनिराज महोदय, हरि ओम्। भगिनि हरि ओम्, नमस्ते महोदय, नमस्ते, नमस्ते। पाठयामि, अनुवदतु। आम्। दाधातोः कर्मणि लट्लकार आत्मनेपदरूपाणि। दाधातोः कर्मणि लट्लकार आत्मनेपदरूपाणि। दीयते दीयेते दीयन्ते। दीयते दीयेते दीयन्ते। दीयसे दीयेथे दीयध्वे। दीयसे दीयेथे दीयस्त्वे दीयध्वे। क्षमताम्। दीये दीयावहे दीयामहे। दीये दीयावहे दीयामहे। अग्रिममपि वदतु। दाधातोः कर्मणि लङ्लकार आत्मनेपदरूपाणि। दाधातोः कर्मणि लङ्लकार आत्मनेपदरूपाणि। अदीयत अदीयेताम् अदीयन्त। अदीयत अदीयेताम् अदीयन्त। अदीयथाः अदीयेथाम् अदीयध्वम्। अदीयेथा अदीयेथाम् अदीयेध्वम्। अदीयथाः अदीयेथाम् अदीयध्वम्। अदीयथा अस्तु। अदीयथा अदीयेथाम् अदीयध्वम्। अदीये अदीयावहि अदीयामहि। अदीये अदीयावहि अदीयामहि। धन्यवादः महोदय, धन्यवादः महोदय, धन्यवादः। अग्रे स्वर्णा भगिनी। राम राम भगिनी। राम राम राम। सहधातोः कर्मणि लट्लकार आत्मनेपदरूपाणि। सहधातोः कर्मणि लट्लकार आत्मनेपदरूपाणि। सह्यते सह्येते सह्यन्ते। सह्यते सह्येते सह्यन्ते। सह्यसे सह्येथे सह्यध्वे। सह्यसे सह्येथे सह्यध्वे। सह्ये सह्यावहे सह्यामहे। सह्ये सह्यावहे सह्यामहे। सहधातोः कर्मणि लङ्लकार आत्मनेपदरूपाणि। सहधातोः कर्मणि लङ्लकार आत्मनेपदरूपाणि। असह्यत असह्येताम् असह्यन्त। असह्यत असह्येताम् असह्यन्त। असह्यथाः असह्येथाम् असह्यध्वम्। असह्यथाः असह्येथाम् असह्यध्वम्।
असह्ये असह्यावहि असह्यामहि। असह्ये असह्यावहि असह्यामहि। उत्तमं, धन्यवादः भगिनी। धन्यवादः। अत्र पूर्वं वयं किं किं पठितवन्तः, कर्मणि भूतकाले प्रयोगः कथं भवति। एकं त प्रत्ययः भवति, अपरं लङ्लकाररूपं भवति इति ज्ञातवन्तः। तस्यैव किञ्चित् पुनरावर्तनं कृत्वा अग्रे सरामः। इदं सर्वं वयं ज्ञातवन्तः, कोऽपि वक्तुम् इच्छति वा? रञ्जनी भगिनी? राम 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 भगिनी। राम राम राम। पठ्यधातोः पठ्यते, पठितः, पठिता, पठितम्, अपठ्यथ। गम गम्यते, गतः, गता, गदितम्, गतम्, सॉरी, गतित, गतः, गतिता, गतम्, अगच्छत, अगम्यत, अगम्यत, गतः, गता, गतम्, अगम्यत। ओके, गतः, गता, गतम्, अगम्यत। क्रीड्यते, क्रीडतु, क्रीड्यते, क्रीडः, क्रीडा, क्रीडितः, क्रीडा, क्रीडितः, क्रीडितः, क्रीडिता, क्रीडितम्, अक्रीडयत्, अक्रीड्यत। अक्रीड्यत, क्रीड्यते, क्रीडितः, क्रीडिता, क्रीडितम्, अक्रीड्यत। पादातौ पिब्यते, पीयते, सॉरी, पीयते, कर्मणि, यू शुड टेल कर्मणि, कर्मणि ओके, फॉर्म्स। पीयते, पीयतः, पीतः, पीतः, पीता, पीतम्, अपीयत, सम्यक्। अपीयत, ओके, पीयते, पीतः, पीता, पीतम्, अपीयत, नीयते, नीतः, नीता, नीतम्, अनीयत। इज दट करेक्ट? यस। हाँ, त्यज, त्यजते, त्यज, त्यज्यते, सॉरी, त्यज्यते, त्यज्यत, त्यज्यता, त्यज्यतम्, अत्यज्यत, अत्यज्य, त्यक्तः, त्यक्तः, त्यक्ता, त्यक्तम्। ओके, त्यज्यते, त्यक्तः, त्यक्ता, त्यक्तम्, अत्यज्यत। क्रीडातुः क्रियते, कृतः, कुरुतः, कृतः, कृता, कृतम्, अक्रियत, अक्रियत। अक्रियत, क्रियते, अस्तु, कृतः, धन्यवादः, कृता, कृतम्, अक्रियत। सम्यक्, धन्यवादः भगिनी। थैंक यू। सो यत् पठितं भवति, वाट् एवर् वी हेव् लर्न्ड्, वी शुड् प्राक्टीस् देम्, देन् ओन्ली वी गेट् टु नो विच् इस् भूतकृदन्त, विच् इस् लङ्लकार फार्म् एण्ड् विच् इस् कर्तरि वर्तमानकाल। सो वि हेव् टु कीप् प्राक्टिसिङ्ग् द फार्म्स्। अग्रे पश्यामः। अधुना अत्र किमस्ति, वयं भूतकालम् अपि ज्ञातवन्तः, वर्तमानकालम् अपि ज्ञातवन्तः। सो वी हेव् लर्न्ड् दट् वाट् इस् द फार्म् इन् लट्लकार, प्रेसेण्ट् टेन्स् एण्ड् पास्ट् टेन्स्। सो एक्साम्पल् इस् गिवन् हियर्, खाद् धातु, खाद्यते, अखाद्यत इस् लङ् लङ्लकार फार्म्। सो यु नीड् टु टेल् फार् अदर् धातुस्।
अमृता भगिनी नमस्ते मैम। नमस्ते। स्मर्यते असर स्मर्यत अस्मर्यता। अस्मर्यत श्रूयते अश्रूयत दादातु दीयते अदीयत ज्ञायते अन्यायत अज्ञायता। अन्यायत सॉरी पाल्यते अपाल्यथ रचते अरचत रचयत सॉरी रचयते अरयचत रच्यते। रच्यते अरच्यत अरच्यत। सम्यक्। अग्रे वंद्यते अपि बध्यते। सॉरी इंद सॉरी बंद बंद हाँ, इस बंध बंद इज ना आउट धातु, बट तो बध्यते फॉर्म विल बी बध्यते। ओ बध्यते अबध्यत क्रातातु ग्रीयते घ्रा घ्रायते। ग्रायते अग्रायत गौ गई ग्रायते इस धातु अग्रायत फॉर गायति। गायत ओ सो गायते गीयते। गीयते अगीयत पच्यते पच्यथ अपच्यता। पच्यता दृ धातु इस ग्रियत धरति इज धरति इन ओ कर्तरी। हाँ धर्यते दधियत ध्रियते। दीयते अति अध्रियता। दीयते अद्रियत कोच लाइक दैट। यस। हाँ पोष पोष पीष्यते अपीष्यथ पोष्यते। पोष्यते पोष्यते। अपोष्यत अपोष्यत नम्यते अनम्यथ अनम्यता। हाँ अस्तु, धन्यवादः भगिनी। थैंक यू मैम थैंक यू सो वी हैव टू ऑब्जर्व सम धातुस। इदानीं वी हैव लर्न्ड कृ धातु, क्रियते। इन द सेम वे ध्रियते, अध्रियता। घ्रा धातु, घ्रायते। सम ऑफ द स्पेशल केसेस आर देयर। इफ इट इज स्मृ उकारांत धातु, देन स्मर्यते। इफ इट इज ऊकारांत भू धातु, देन भूयते। एंड दा, सो हियर द दा धातु फॉर धा धातु, इट बिकम्स दीर्घ। सो दोस टाइप ऑफ चेंजेस वी नीड टू ऑब्जर्व। घ्रा धातोः अर्थः गंधम जिघ्राति इति, स्मेलिंग। घ्रायते। इदानीं अत्र वी हैव लंग लकार फॉर्म्स इन कर्मणि। सो हियर सम ऑफ द फॉर्म्स आर देयर विच यू नीड टू टेल द हिडन फॉर्म्स हियर। सो प्लीज ऑब्जर्व दिस। प्रथम पुरुष, मध्यम पुरुष एंड उत्तम पुरुष। प्रमोद महोदय। Can you hear me? यस यस। राम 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 राम। अवृध्यत अवृध्येताम अवृध्यंत सम्यक्। असव्यथाः असव्येताम नो, प्रथम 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 पुरुष ओनली। सो हियर पुरुष यू हैव टू ऑब्जर्व। ओ सॉरी प्रथम पुरुष ओनली ओके ओके अपठ्यत अवृद्ध असेव्यत असव्येताम असव्यंत असेव्यंत एम सो राइट असेव्यता, असेव्येता। असेव्येताम असेव्यंत सम्यक्। मध्यम पुरुष अद्रियथाः अद्रियेथाम अद्री यद्वम मध्यम पुरुष अनम्यथाः अनम्येथाम अनम्यध्वम उत्तम पुरुषः अकथ्ये
अकथ्या वही अकथ्या मही, उत्तम पुरुषः अक्षिप्ये अक्षिप्या वही अक्षिप्या अक्षिप्ये अक्षिप्या व मही, सम्यक। अक्षिप्ये अक्षिप्या वही या वही अक्षिप्या मही। अक्षिप्या मही। धन्यवाद। धन्यवाद महोदया। क्षिप मीनिंग इज टू थ्रो, क्षिपति इति कर्तरी, क्षिप्यते इति कर्मणि, कथयति टू टेल, सो सेम, ध्रियते टू वेर, धृ धातु धरति इति भवति। सो नेक्स्ट, कोहम महोदय, नमो नमो नमः नमः। भगिनि। पठ्यतां वा पठतां वा? आम् वक्तुं पठतु। अज्ञायत अज्ञायेताम् अज्ञायन्त, अधीयत अधीयेताम् अधीयन्त, अपच्यथाः अपच्येताम् सॉरी अपच्येथा आम अपच्यन् अपच्यध्वम्, अपच्यथाः अपच्येथाम् अपच्यध्वम्, मध्यमपुरुषम्, अगम्येथाः अगम्येथाम् अगम्येध्वम्, उत्तमपुरुषम्, अलिक् अलिखम् अलिखे अलिख्ये अलिख्ये अलिख्यावहि अलिख्यामहि, अवन्द्ये अवन्द्यामहि अवन्द्यावहि अवन्द्यामहि। उत्तमं महोदय। धन्यवादः। सो हियर, धन्यवादः। सो हियर सम ऑफ द, फॉर एग्जांपल, फॉर टू प्रैक्टिस आई हैव गिवन लाइक दिस, बट यू नीड टू नो द फॉर्म्स इन ऑल थ्री पुरुषास एंड थ्री वचनास आल्सो अग्रे। सो इन द लास्ट क्लास आई टोल्ड दैट व्हेन एवर द उपसर्ग comes, then how we have to how the form will change in lang lakara, so that I will inform in the next class. I said in the previous session. So if you observe here, pratigachati, pratigachati iti kriya padam asti, atra kim asti, upasarga asti, kaha upasarga, prati iti upasarga asti, तरी उपसर्गम पुनः क्रियापदम विभजनम कुर्मः चेत् प्रति गच्छति इति लभ्यते। आदौ कर्तरी प्रयोगे कथम भवति इति पश्यामः। इदानीं गच्छति इति लट्लकारः अस्ति, तरी गच्छति इत्यस्य लंग्लकारः किं भव, लंग्लकारे किं रूपम्? अगच्छत् इति कर्तरी, आदौ कर्तरी एव वदामि, अगच्छत् इति लंग्लकारः भवति, तर्हि किं भवति? प्रति अगच्छत्। अत्र किमपि कर्तुं शक्नुमः वा? अत्र इकारः अस्ति, इदानीं सन्धिः अत्र भवति वा इति द्रष्टव्यम्। इकारः अस्ति पूर्वपदस्य अन्ते, परवर्णः अकारः अस्ति, सो इकारः पूर्ववर्णः अकारः परवर्णः, तर्हि अत्र किं भवति? इकारः अकारः अस्ति चेत् कः सन्धिः भवति? यण् सन्धिः भवति। यण् सन्धौ कः नियमः अस्ति? सो द इकार विल् बि रीप्लेस्ड् बै यु। तत्र उदाहरणं किं? प्रति एकं, प्रत्येकम् इति उदाहरणम्। अत्र अपि किं भवति? इकारस्य स्थाने यु इति आदेशः भवति, तदा प्रत्यगच्छत् इति भवति। अतः यदा उपसर्गसहिताः धातवः, उपसर्गसहितं क्रियापदं यदा भवति, तदानीं लङ्लकारे, लङ्लकारे एवं सन्धिकार्यं भवति। इदम् इदानीं प्रत्यगच्छत् इति कर्तरी रूपम्। तर्हि कर्मणि कथं भवति इति पश्यामः। प्रतिगच्छति इत्यस्य किं, गच्छति इत्यस्य किं भवति? गम्यते इति भवति, तर्हि क्रियापदं
प्रतिगम्यते, प्रतिगम्यते इति अस्ति। इदानीं गम्यते इत्यस्य लङ्लकाररूपं किम्? अगम्यत। ज्ञातवन्तः अगम्यत, अध्रियत, अक्रियत इत्यादि लङ्लकाररूपाणि। तर्हि प्रति अगम्यत इति लङ्लकारः। अत्रापि यण्सन्धेः प्रसक्तिः अस्ति, अतः किं भवति? त् प्लस् यु प्लस् अ, प्रत्यगम्यत। इकारस्य स्थाने यु इति आदेशः भवति, अतः त्य अत्र प्रत्य इति भवति, प्रत्यगम्यत इति अत्र सन्धिकार्यमस्ति। इदं कुत्र? कर्मणि प्रत्यगम्यत इति भवति। अत्र केचन दोषान् कुर्वन्ति। इदानीम् अगच्छत्, अगम्यत इति अ इति अस्ति खलु, अतः किं कुर्वन्ति? अकारम् अत्र प्रति इत्यस्य पूर्वं स्थापयन्ति। ये न जानन्ति, परन्तु सः दोषः। अप्रत्यगच्छत् अथवा अप्रतिगच्छत् इति दोषः, अप्रत्यगम्यत अथवा अप्रतिगम्यत इत्यादयः दोषाः। सो वाट् आर् द करेक्ट् फार्म्स्? प्रत्यगच्छत्, प्रत्यगम्यत, दीस् आर् द करेक्ट् फार्म्स् इन् कर्तरि एण्ड् इन् कर्मणि। तर्हि तस्य इतोपि इदानीं गम् धातुं दृष्टवन्तः, इतरेषां धातूनां कथं भवति इति क्रमेण पश्यामः। इदं स्मरन्तु, प्रतिगच्छति भवति, अनन्तरं लङ्लकाररूपं रूपं भवति, अनन्तरं सन्धिकार्यं भवति। इदानीम् अत्र एकं पश्यामः कथमिति, अनन्तरं वक्तव्यं कथं भवति इति। प्रक्षालयति इति क्रियापदम् अस्ति। कर्तरि, कर्तरिरूपम् अस्ति प्रक्षालयति। तर्हि उपसर्गः किम् अस्ति अत्र? प्र इति उपसर्गः। क्षाल्यते, क्षालयति, वाट् इस् द कर्मणि फार्म् आफ् क्षालयति? क्षाल्यते। सो प्र क्षाल्यते। लङ् रूपं लेखनीयं, लङ् किं भवति? अक्षाल्यत। अगम्यत इति यथा भवति, अक्षाल्यत, प्र अक्षाल्यत। इदानीम् अत्र इफ् यु अब्सर्व् हियर्, प्र द पूर्व इन् द पूर्ववर्ण इस् अकार, प प्लस् ऋ प्लस् अ, पूर्ववर्ण इस् अकार। हियर् आल्सो इन् परवर्ण अकार इस् देर्, सो अ प्लस् अ आ, इट् इस् स्वरसन्धि। सो किं भवति? प्राक्षाल्यत, प्राक्षाल्यत इति भवति। एवम् अग्रे किं कथं रूपं भवति इति। श्रीलता भगिनी, नमस्ते। नमस्ते। प्र प्लस् दर्शयति, कर्मणि रूप, दर्शयति सिन् कर्तरि, कर्मणि, कर्मणि प्र प्लस् दर्शयते, दर्श्यते। सो इफ यू ऑब्जर्व हियर, क्षालयति, क्षाल्यते, ओके, दर्शयति, दर्श्यते, दर्श्यते, प्र प्लस् दर्श्यते, प्र प्लस् अदर्श्यते, अदर्श्यत, प्रादर्श्यत। सम्यक्। अवगच्छति, अवा प्लस् गम्यते, अवा प्लस् अगम्यत, अवागम्यत। सम्यक्। उपकरोति, उपा प्लस् करोति, उपा प्लस् करोति क्रियते। सम्यक्। उपा प्लस् क्रियते, उपा प्लस् अक्रियत, उपाक्रियत, इस् इट् राइट्? यस्, सम्यक्। प्रशंसति, प्र प्लस् शंस्यते, शस्यते इति भवति, प्रा प्लस् शस्यते,
प्रा प्लस अशस्यते प्राश अशस्यता अशस्यता प्राशस्यता प्राशस्यता प्राश सम्यक निराकरोति निरा प्लस पुरी हाँ क्रियते व्हाट हियर टू उपसर्गास आर देयर निर इज द उपसर्ग मैम हाँ एंड वन मोर निर प्लस ओके निर प्लस अकरोति सो निर निर प्लस आ प्लस निर क्रियते आ प्लस क्रियते ओके देर आर टू उपसर्गस निर प्लस यस आ प्लस क्रियते निर प्लस आ प्लस अक्रियता निराक्रियता निर प्लस सम्यक अनुसरति अनु प्लस सरति इज श्रु धातु मैम यस सो लाइक कृ धातु ओनली करोति क्रियते सरति श्रीयते श्रीयते सम्यक अनु प्लस श्रीयते अनु प्लस अश्रीयता अनु प्लस आ उ प्लस आ उ प्लस मधु आ प्लस अरिहि मध्वरिहि मध्वरि यस अन्वसरति अन्वसरत अन्वसरत सॉरी अन्वश्रीयत क्षम्यतम अन्वश्रीयत ओके बिकॉज कर्मणि यस वृद्धि सर हाँ वृद्धि वा वकार अनु प्लस अ उकार प्लस अ ओ इट्स यन संधि यण संधि सम्यक धन्यवादः भगिनी धन्यवादः सो अतः पूर्वं किमर्थं सन्धिं पठितवन्तः इति इदानीं ज्ञातवन्तः इति मन्ये यत्र उपसर्गसहिता सहितं क्रियापदं भवति तत्र लङ्लकार लङ्लकाररूपेषु सन्धिकार्यम् अवश्यं करणीयम् इदानीं कः वदति पी एस् कृष्णन् महोदय लट्टि लट् लकार अभिनन्द अभिनन्द्यत यू हैव टू स्प्लिट द उपसर्ग एंड लट फॉर्म अभि प्लस नन्द्यते नन्द्यते हाँ अभि लंग प्लस लकार अभिनन्द्यत सम्यक अभ्यानन्द्यत अभ्यनन्द्यत अभ्यनन्दत अव प्लस चिन्य चिन्वते चीयते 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 अव प्लस चीयते अव प्लस अवचि अव चीयत अचीयत अव प्लस अचीयत अवाचीयत सम भव्यते सम भूधातु भवति भूयते भूयते सम प्लस भूयते सम प्लस अभूयत अभूयत समभूयत सम उद्भवति देर आर टू उपसर्गास आर देर सम सम उ भवते भूयते सम प्लस उ प्लस भूयते सम प्लस उ प्लस अभूयत संव भय भूयत समुद भूयत समुद वच उद्भव ओके समुद भूयत परी प्लस हर्यते हरति ह्रियते ह्रियते परी प्लस अहर्यत अह्रियत अक्रियत पर्यकृत पर्यक्रियत पर्यह्रियत प्रति प्लस शृणोति प्रति प्लस श्रूयते परि प्लस अश्रूयत पर्यश्रूयत प्रत्यश्रूयत अच्छा ओ सॉरी प्रत्यश्रूयत विलंबते वि प्लस लंब्यते वि प्लस अलंब्यत व्यलंब्यत सम्यक् उत्तमं महोदय धन्यवादाः थैंक यू इदानीम् अत्र ज्ञातवन्तः इति मन्ये
संधि कथम करनीया इति। इकारः अकारः अस्ति चेत् यण् संधि भवति, अत्र विशेषरूपेण समुद्भवति इति अस्ति। सम उत् इति उपसर्गद्वयम् अस्ति, अतः अत्र किं भवति, मु उ भवति चेत् तस्य मेलनं कुर्मः चेत् मु इति भवति, समुत् इति पश्यामः इदानीं। समुत् अभूयत इति अस्ति चेत् अत्र व्यञ्जनसन्धिः एका भवति, तदानीं रूपं समुदभूयत इति भवति। समुद्भूयत इति दोषः, समुदभूयत। अत्रापि सम अभूयत इति भवति अस्ति, समभूयत, म एंड अ म, सो समभूयत। सो इकारः अस्ति परि इत्यत्र पूर्ववर्णः इकारः, इकारः अकारः अस्ति चेत् सेम् एस् एन् एन् हियर् अभ्यनन्द्यत, इन् द प्लेस् आफ् इकार यु विल् टेक् प्लेस् देर्, सो पर्यह्रियत, हियर् आल्सो इकार ईस् रीप्लेस्ड् वित् यकार, प्रत्यश्रूयत। वि व्यलम्ब्यत, इकारस्य स्थाने यु इति स्थापनीयम्, अनन्तरं वर्णान् योजयामः, व्यलम्ब्यत इति भवति। एवम् उपसर्गाः यदा भवन्ति तदानीं लङ्लकारे सन्धिकार्यं, वि नीड् टु डू द सन्धि, आफ्टर् द दट् ओन्ली वि गेट् द लङ्लकार फार्म्स्। सो तर्हि किं समरि किं किम् इति पश्यामः। भूतकाले कर्तरिप्रयोगे कः प्रत्ययः भवति, क्तवतु प्रत्ययः भवति। तवतु प्रत्ययरूपं पठितवान् पठितवती, गतवान् गतवती, लिखितवान् लिखितवती इति भवति। कर्मणि प्रयोगे क्त प्रत्ययः भवति, रूपाणि पठितः पठिता पठितं, गतः गता गतं, लिखितः लिखिता लिखितम् इति भवति। लङ्लकारे तत्र सन्धिकार्यं भवति, अनन्तरं रूपं कथं भवति, अपठत् अगच्छत् अलिखत् अशृणोत् इत्यादि रूपाणि भवन्ति। तर्हि लङ्लकारे कर्मणि प्रयोगे कथं भवति, अपठ्यत अगम्यत अलिख्यत इति रूपाणि भवन्ति। लङ्लकारे कर्तरिप्रयोगे सोपसर्गधातुप्रयोगे सन्धिकार्यम् अनिवार्यम्, सोपसर्ग मीन्स् उपसर्गसहितं, वेन् धातु ईस् वित् उपसर्ग देन् वी हेव् टु डू सन्धि इन् लङ्लकार फार्म्। सो इफ् इट् ईस् आल्मोस्ट् यण् सन्धि यण् सवर्णदीर्घसन्धि विल् कम् आल्मोस्ट् समवेर् वाट् विसर्गसन्धिमेकम्। सो हियर् प्रापठत् प्र अपठत् प्रापठत्, अव अगच्छत् अवागच्छत्, अनु अगच्छत् अन्वगच्छत् इत्यादि रूपाणि इन् कर्तरि फार्म्। कर्मणि अपि सेम्, वेन् द धातु ईस् वित् उपसर्ग देन् वी हेव् टु डू द सन्धि एण्ड् विल् गेट् द करेक्ट् फार्म्। सो पठति पठ्यते लङ्लकार ईस् अपठ्यत, सो प्र प्लस् अपठ्यत प्रापठ्यत। गम् धातु गम्यते ईस् लट्लकार एण्ड् अगम्यत ईस् लङ्लकार, अव प्लस् अगम्यत अवागम्यत दीर्घ विल् बिकम्। अनु गच्छति गम् गच्छति इत्यस्य लट्लकार इन् कर्मणि, गम्यते अगम्यत लङ्लकार, अनु इति उकारः अस्ति, पूर्ववर्णस्य अन्ते उकारः अस्ति, परवर्णस्य आदौ अकारः अस्ति। उकारः अकारः अस्ति चेत् कः सन्धिः भवति, तत्र यण् सन्धिः भवति।
उदाहरणं किम् आसीत् मध्वरिहि मधु प्लस अरिहि मनु प्लस अन्वन्तरं मन्वन्तरं तद्वत् अन्वगम्यत इति भवति एवं कर्तरी क्तवतु प्रत्ययः कर्मणि क्तव प्रत्ययः वाक्यानि अपि ज्ञातवन्तः बालकः पुस्तकं पठितवान् बालकेन पुस्तकं पठितम् अत्र लङ्लकारे बालकः पुस्तकम् अपठत् बालकेन पुस्तकम् अपठ्यत बालकः पुस्तकं प्रापठत् प्रापठत् विशेषरूपेण पठितवान् सर्वं तत्र किं किम् अस्ति तत्सर्वम् अवगतवान् इत्यस्मिन् अर्थे प्रापठत् बालकेन पुस्तकं प्रापठ्यत एवं वाक्यानि भवन्ति सो चाटुश्लोकः इति कश्चन विभागः अस्ति परिचये चाटुश्लोकः नाम किं तत्र किमर्थं चाटुश्लोकः इति उच्यते इति चेत् तत्र प्रियवाक्यं सूचयति इति एकः अर्थः अस्ति प्रेम्णा मिथ्याभाषणं तत्र वस्तुतः इदानीं चमत्कारः भवति न इति वि केनाट् से डैरेक्ट्लि ऐ कान्ट् डू दिस् आर् समवेर् यू हेव् टु इग्नोर् सम् थिङ्ग्स् देन् यू विल् से इन् द नैस् वे ऐ कान्ट् डू दिस् लैक् दट् सो प्रेम्णा तस्य कदाचित् निराकरणमपि भवति कदाचित् मिथ्याभाषणं तदपि भवितुमर्हति चमत्कारयुक्तं भवति सो इफ् वि से इफ् वि सी द चाटुश्लोकास् दे वि केनाट् गेट् द एक्साक्ट् मीनिङ्ग् वाट् द पोयट् वाण्ट्स् टु से वि केनाट् गेट् दट् बट् वेन् वि गो टु द मीनिङ्ग् वर्ड् बै वर्ड् देन् वि गेट् टु नो द रियल् मीनिङ्ग् so in sahitya they say vachyartha and lakshyartha so in vachyartha we cannot guess this is the exact meaning but when we see the meaning deeply then the lakshyartha will be different so and one more thing it is like a prahelika riddles so sometimes it will give the answer or sometime it will we have to think a little bit putting some effort in there so now let us go to first chatushloka before that there is a one small story what is the story let us know ekah panditah asti samskritam janati shastram ityadikam sarvam janati panditah asti तस्य एका पुत्री अस्ति तस्य एका पुत्री अस्ति सा अपि संस्कृतं जानाति पण्डिता अपि अस्ति विदुषी अस्ति सा युवती जाता विवाहार्थं वरान्वेषणं कुर्वन् अस्ति पिता अतः बान्धवान् सूचयति एवं वरं अन्विषतु इति सूचयति एवं यदा सूचयति तदानीं कश्चन अस्तु अहमपि संस्कृतं पठितवान् अस्मि अहं पश्यामि बालिकाम् इति वदति एषः कथं संस्कृतं जानाति इत्युक्ते सामान्यस्तरे संस्कृतं जानाति रामशब्दादिकम् अकारान्तशब्दान् एतादृशान् शब्दान् शब्दज्ञानं अस्य युवकस्य अस्ति अतः सः अहमपि पण्डितः इति चिन्तयति अतः पुत्री किं वदति पुत्री अपि न जानाति पण्डितः इति वदति तस्य पाण्डित्यं कीदृशम् इति न जानाति अतः पितरं वदति पिता अहं वरस्य परीक्षां कर्तुम् इच्छामि इति वदति अस्तु इति पिता अङ्गीकरोति तर्हि वरं प्रश्नत्रयं पृच्छति के ते प्रश्नाः इति चेत् विहस्य
विहाय अहम् एतेषां व्याकरणविशेषं वदतु इति पृच्छति। प्रश्नः कः अस्ति? विहस्य विहाय अहम् एतेषां व्याकरणविशेषं वदतु इति पृच्छति। इदानीम् एषः किं करोति युवकः? सः पण्डितं मन्यते स्वात्मानम्। अतः अस्तु, किं सः रामशब्दं जानाति? तर्हि रामस्य षष्ठी अस्ति, अतः विहस्य इत्यपि षष्ठी विभक्तिः इति वदति। अनन्तरं विहाय रामः रामौ रामौ रामान् रामाः इति पठन् रामाय चतुर्थी विभक्तिः इति वदति। विहाय इत्यस्य चतुर्थी विभक्तिः, यथा रामाय चतुर्थी अस्ति, इन् द सेम् वे विहाय इस् आल्सो चतुर्थी विभक्ति। अनन्तरम् अहम् इति अन्तिमः प्रश्नः। अहं रामं रामौ रामान् द्वितीया, रामम् इस् द्वितीया, सो इट् इस् द्वितीया विभक्ति। अहम् इस् आल्सो द्वितीया विभक्तिः इति वदति। तदानीम् एषा युवती किं, पुत्री, पण्डितस्य पुत्री किं वदति? अस्तु, इदानीं परीक्षां कृतवती, तर्हि उत्तरं किमिति सूचनीयं खलु पितरं। तदा पितरं वदति, यस्य षष्ठी चतुर्थी च विहस्य च विहाय च यस्याहं च द्वितीया स्यात् द्वितीया स्यामहं कथम् इति वदति। अत्र अर्थः कः? यस्य पुरुषस्य अथवा यस्य युवकस्य, विहस्य इति षष्ठी भवति, विहाय इति चतुर्थी विभक्तिः, अपि च अहम् इति यदस्ति द्वितीया विभक्तिः भवति, तस्य अहं द्वितीया कथं स्याम् इति पृच्छति। अत्र द्वितीया इत्युक्ते पत्नी इत्यस्मिन् अर्थे अपि द्वितीया इति पर्यायपदम् अस्ति। सो एवं सा उत्तरं सूचयति। सा डैरेक्ट्लि ऐ कान्ट् इति सा उत्तरं न वदति, एवं रूपेण सा उत्तरं वदति। तर्हि विहस्य इत्यस्य किं समीचीनम् उत्तरं किम्? विहस्य इति ल्यबन्ताव्ययम्, ल्यबन्ताव्ययम्। वि इति उपसर्गः, हस् धातुः, ल्यप् प्रत्ययः अस्ति। सो विहस्य, इफ् यु अब्सर्व्, इफ् यु रिमेम्बर्, आगत्य इति आसीत्, आ उपसर्गः, गम् धातुः, ल्यप् आगम्य, आगत्य इति उभयं भवति। सो हियर् विहस्य इस् ल्यबन्ताव्ययम्। विहाय, हियर् हा धातु, जहाति इस् कर्तरिरूपं, जहाति विहाय इति भवति। मीनिङ्ग् इस् त्यक्तवान् इति, त्यक्त्वा विहाय। अहम् इति अस्मत् शब्दः, अहम् आवां वयं, वयं शब्दं पठितवन्तः एतं शब्दं। सो प्रथमा विभक्ति एकवचनं, सः किम् उक्तवान्? द्वितीया इति उक्तवान् इति प्रथमस्य चाटुश्लोकस्य सारः। इदं कदाचित् स्मरणार्थम् एवं रागरूपेणापि वदन्ति, यस्य षष्ठी चतुर्थी च विहस्य च विहाय च यस्याहं च द्वितीया स्यात् द्वितीया स्यामहं कथम् इति। एवं रागरूपेण वदामः चेत् स्मरणं स्मर्तुं योग्यं भवति इति रागरूपेणापि अभ्यासं कुर्वन्ति। एवम् अग्रे अपि तत्र इतोपि चाटुश्लोकाः सन्ति, तानपि वयम् अग्रे पश्यामः। तर्हि अद्य किं किं पठितवन्तः वयम्? रिविजन् आफ् क्त प्रत्यय एण्ड् लङ्लकार, एण्ड् लङ्लकारे वेन् उपसर्गा इस् देर् सन्धिकार्यं हेपन्स्, सो सन्धिकार्या आफ्टर् सन्धिकार्य ओन्ली वी गेट् द लङ्लकार फार्म् इन् कर्तरि एण्ड् कर्मणि। वी नीड् टु डू सन्धि, सन्धि इस् कम्पल्सरी वेर् उपसर्गा इस् देर्। सो चाटुश्लोकः एवं ज्ञातवन्तः। प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति। केचन प्रश्नाः उक्ताः घ्राधातोः,
टू स्मेल इति अर्थः अहं प्रथमा वा द्वितीया वा अस्मशब्दं पठितवन्तः खलु अहम् आवां वयं माम् इति द्वितीया सो अहम् इस् प्रथमा विभक्ति प्रश्नाः न सन्ति तर्हि किञ्चित् अष्टाध्यायी डाट् काम् पूर्वं कदाचित् प्रतिपादितमासीत् परन्तु तत्र स्क्रीन् शेर् न जातम् इति बहूनां प्रश्नः आसीत् अधुना स्क्रीन् दृश्यते वा केन् यू सी द स्क्रीन् नौ केन् यू सी द स्क्रीन् नौ ओके फैन् सो दिस् ईस् अष्टाध्यायी डाट् काम् वेब्सैट् सो हियर् देर् आर् सो मेनि आप्षन्स् आर् देर् सूत्रपाठ धातुपाठ शब्दपाठ कोशान्वेष कोर्सस् एण्ड् यूट्यूब् सम् मोर् सो वी नीड् धातु एण्ड् शब्दपाठ मेन्लि इन् दिस् लेवल् इफ् यु क्लिक् आन् धातु केन् यु सी द स्क्रीन् इफ् नाट् प्लीस् ओके यु केन् सी सो हियर् सर्च् आप्षन् ईस् आल्सो देर् एण्ड् यु केन् एड् फिल्टर्स् फार् एक्साम्पल् इफ् ऐ गो टु भू धातु सो ऐ विल् गेट् आल् द लकार फार्म्स् हियर् भू धातु लट् लिट् लुट् लिट् लोट् लङ् लैक् दिस् आल् लकार फार्म्स् ऐ विल् गेट् इन् कर्तरि हियर् यु केन् चेञ्ज् भावे एण्ड् कर्मणि प्रयोग बोत् रूपास् फार्म्स् विल् बि सेम् सो दिस् ईस् फार् कर्मणि एण्ड् भावे प्रयोग भूयते भूयते भू धातोः भूयते इति कर्मणि रूपं ज्ञातवन्तः तर्हि लङ्लकारे अभूयत इति ज्ञातवन्तः सो अभूयत इस् देर् अभूयत अभूयेताम् अभूयन्त अन्यानि अपि सन्ति तत्र सद्यः तत्र एते विषयाः मास्तु एतद्वयं भवन्तः द्रष्टुं शक्नुवन्ति इदानीं शब्दपाठम् एकवारं पश्यामः शब्दपाठः इति अस्ति अत्र अकारान्तशब्दाः एवं दीर्घ आवलिः बिग् लिस्ट् इस् देर् बट् यु केन् एड् फिल्टर्स् हियर् सो अकारान्त अन्त्यवर्ण वि नीड् अकारान्त सो अकारान्त विच् लिङ्ग यु वाण्ट् पुल्लिङ्ग स्त्रीलिङ्ग आर् नपुंसकलिङ्ग सो अकारान्त पुल्लिङ्ग एण्ड् नपुंसकलिङ्ग इफ् यु क्लिक् एण्ड् जस्ट् क्लिक् हियर् and you will get all the akaranta shabdas here so if you want other just click on remove filters and go to add filters so if you, you can click any other rikaranta or kakaranta anything so you can select all three lingas also so kakaranta something is not there so now this will akaranta only 1 minute so okaranta shabdas all shabdas are there here go shabda we have learnt and go shabda we learnt that it is in pullinga and strilinga so the same way it is showing here okaranta pullinga okaranta strilinga if you go here you will get the you will get all the forms here so evam asya upayogam kartum shaknumah asya link tatra pdf madhye उपलभ्यते अत्र प्राप्तुं शक्नुवन्ति अन्ये केऽपि प्रश्नाः सन्ति वा एकक्षणं सो मिलति द तव तु फार्म्स् आर् मिलितवान् मिलितवती मिलितवत् हौ वि से गतवत् इन् द सेम् वे मिलितवत् लिखितवत् पठितवत् सो जस्ट् नौ ऐ हेव् शोन् द फिल्टर्स् एडिङ्ग् फिल्टर्स् you have to select the you have to select add filters here you need to select which anta you want takaranta so options are here so now if I select sakaranta then here you can select any pullinga strilinga or napumsakalinga by click here it is there you have to click there then all the shabdas will display here which shabda you want so vidvas shabda is there if you want vidvas shabda you have to go there and you can see the forms here vibhakti forms here vidwan vidvamsau vidvamsah like this forms are there
So, and the meaning is also given here. PDF, all the PDFs are available in your dashboard only, where the curriculum is uploaded. You can see. So, where you are accessible for the videos, below only you will get the PDFs. So, avagatam iti manye. Idi prashnaha santi chet. Praya sarve prashnaha. Sarvesham prashnanam samadhanam dattam. Tarhi samapayamaha. Itopi ye test na svikritantaha. You can take the test for your practice. So, if you raise hand during the session, then only I can see you and I can ask questions to you. Asto. Dhanyavadaha. Ram Ram Ram. Abhyasam kurvantu. Shabdanam punaha dhatu rupanam. Kartari karmani forms and sandhi. Remember all these things. So, agrima budhavasari punarmilamaha. राम राम राम।